भगवते वासुदेवाय कृष्णं नारायणं वंदे कृष्णं वंदे व्रजप्रियं कृष्णं द्वैपायनं वंदे कृष्णं वंदे प्रथासुतं नमो नमः श्रीमद्भागवत महापुराणस्य अध्ययनार्थम् अस्मिन् उपक्रमे भवतां हार्दं स्वागतम्। गतपाठे वयं पञ्चसप्ततितमं षट्सप्ततितमं सप्तसप्ततितमं अष्टसप्ततितमं च श्लोकं पठितवन्तः। अस्मिन् पाठे एकोनाशीतितमं अशीतितमं च श्लोकं पठिष्यामः। भक्तिरुवाच, अर्थात् देवी भक्तिः उक्तवती, सुरर्षे त्वं हि धन्योऽसि मद्भाग्येन समागतः, साधूनां दर्शनं लोके सर्वसिद्धिकरं परम्। पदच्छेदः सुरर्षे त्वं हि धन्यः असि मद्भाग्येन समागतः, साधूनां दर्शनं लोके सर्वसिद्धिकरं परम्। पदपरिचयः भावार्थः च। सुरर्षे इति इकारान्त पुंलिङ्गस्य सुरर्षि इति शब्दस्य संबोधन प्रथमा विभक्तेः एकवचनान्तं रूपं, हे देवर्षे इति भावः। त्वम् इति सर्वनाम्नः दकारान्त पुंलिङ्गस्य युष्मद् इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं, भवान् इति भावः। धन्यः इति अकारान्त पुंलिङ्गस्य धन्य इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं, पुण्यवान् इति भावः। असि इति असभुवि इति परस्मैपदिनः धातोः कर्तरिलट्लकारस्य मध्यमपुरुषस्य एकवचनान्तं रूपं, वर्तसे इति भावः। मद्भाग्येन इति अकारान्त नपुंसकलिङ्गस्य मद्भाग्य इति शब्दस्य तृतीया विभक्तेः एकवचनान्तं रूपं, मम भाग्यवशात् इति भावः। समागतः इति अकारान्त पुंलिङ्गस्य समागत इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं, समुपस्थितः इति भावः। साधूनाम् इति उकारान्त पुंलिङ्गस्य साधु इति शब्दस्य षष्ठी विभक्तेः बहुवचनान्तं रूपं, साधुपुरुषाणाम् इति भावः। दर्शनम् इति अकारान्त नपुंसकलिङ्गस्य दर्शन इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं, वीक्षणम् इति भावः। लोके इति अकारान्त पुंलिङ्गस्य लोक इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं, संसारे इति भावः। सर्वसिद्धिकरम् इति अकारान्त नपुंसकलिङ्गस्य सर्वसिद्धिकर इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं, सर्वसिद्धिकारकम् इति भावः। परम् इति अकारान्त नपुंसकलिङ्गस्य पर इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्, उत्तमम् इति भावः। अन्वयः सुरर्षे, त्वं हि धन्यः असि मद्भाग्येन समागतः, लोके साधूनां दर्शनं परं सर्वसिद्धिकरं। भावार्थः, हे देवर्षे, भवान् धन्यः अस्ति, मम परमसौभाग्यकारणेन भवान् समागतः अस्ति। संसारे साधुपुरुषाणां दर्शनं
परमं कल्याणकारकम् अस्ति। भावार्थ, हे देवर्षे, आप धन्य हैं, मेरे परम सौभाग्य के कारण आप आए हुए हैं। संसार में साधु पुरुषों का दर्शन सभी सिद्धियों का परम कारण है। जयति जगति मायां यस्य कायाधवस्ते वचन रचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोयं सकलकुशलपात्रं ब्रह्मपुत्रन्नतास्मि। पदच्छेदः जयति जगति मायां यस्य कायाधवः ते वचनरचनम् एकं केवलं च आकलय्य ध्रुवपदम् अपि यातः यत्कृपातः ध्रुवः अयं सकलकुशलपात्रं ब्रह्मपुत्रं नता अस्मि। पदपरिचयः, भावार्थः च। जयति इति जि अभिभवे इति परस्मैपदिनः धातोः कर्तरि लट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपं जयं प्राप्नोति इति भावः। जगति इति तकारान्त नपुंसकलिङ्गस्य जगत् इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं संसारे इति भावः। मायाम् इति आकारान्त स्त्रीलिङ्गस्य माया इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं मायाम् इति भावः। यस्य इति सर्वनाम्नः दकारान्त पुंलिङ्गस्य यद् इति शब्दस्य षष्ठी विभक्तेः एकवचनान्तं रूपं यस्य महामुनेः इति भावः। कायाधवः इति अकारान्त पुंलिङ्गस्य कायाधव इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं कयाधूपुत्रः प्रह्लादः इति भावः। ते इति सर्वनाम्नः दकारान्त पुंलिङ्गस्य युष्मद् इति शब्दस्य षष्ठी विभक्तेः एकवचनान्तं रूपं तव इति भावः। वचनरचनम् इति अकारान्त नपुंसकलिङ्गस्य वचनरचन इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम् उपदेशम् इति भावः। एकम् इति अकारान्त नपुंसकलिङ्गस्य एक इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम् एकम् इति भावः। केवलम् इति अकारान्त नपुंसकलिङ्गस्य केवल इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं केवलम् इति भावः। आकलय्य इति कृदन्तम् अव्ययं धारयित्वा इति भावः। ध्रुवपदम् इति अकारान्त नपुंसकलिङ्गस्य ध्रुवपद इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं ध्रुवनामकं पदम् इति भावः। यातः इति अकारान्त पुंलिङ्गस्य यात् इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं प्राप्तवान् इति भावः। यत्कृपातः इति अव्ययं यस्य कृपायाः कारणात् इति भावः। ध्रुवः इति अकारान्त पुंलिङ्गस्य ध्रुव इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं सुनीतिपुत्रः ध्रुवः इति भावः। अयम् इति सर्वनाम्नः मकारान्त पुंलिङ्गस्य इदम् इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं एषः इति भावः। सकलकुशलपात्रम् इति अकारान्त नपुंसकलिङ्गस्य सकलकुशलपात्र इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं सर्वमङ्गलमयम् इति भावः। ब्रह्मपुत्रम् इति अकारान्त पुंलिङ्गस्य ब्रह्मपुत्र इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं
ब्रह्मदेवस्य पुत्रं देवर्षिं नारदम् इति भावः। नता इति आकारान्त स्त्रीलिङ्गस्य नता इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं। प्रणता इति भावः। अस्मि इति असंभुवि इति परस्मैपदिनः धातोः कर्तरि लट्लकारस्य उत्तमपुरुषस्य एकवचनान्तं रूपम्। अस्मि इति भावः। अन्वयः। यस्य ते केवलम् एकं वचनरचनम् आकलय्य कायाधवः जगति मायां जयति। यत्कृपातः अयं ध्रुवः अपि ध्रुवपदं यातः तं सकलकुशलपात्रं ब्रह्मपुत्रं नता अस्मि। भावार्थः। यस्य भवतः केवलम् एकम् एव उपदेशं धारयित्वा कयाधूपुत्रः प्रह्लादः संसारे मायायाः उपरि विजयं प्राप्तवान् आसीत्। ध्रुवः अपि भवतः एव कृपया ध्रुवपदं प्राप्तवान् आसीत्। भवान् सर्वमङ्गलमयः ब्रह्मदेवस्य पुत्रः च वर्तते। अहं भवन्तं नमस्करोमि। भावार्थ। जिस आपके केवल एक ही उपदेश को धारण करके कयाधू के पुत्र प्रह्लाद ने संसार में माया पर विजय प्राप्त कर लिया था, ध्रुव ने भी आपकी ही कृपा से ध्रुव पद को प्राप्त किया था। आप सर्वमंगलमय और ब्रह्मा जी के पुत्र हैं। मैं आपको नमस्कार करती हूँ। अस्मिन् पाठे वयम् एकोनाशीतितमम् अशीतितमम् च श्लोकम् पठितवन्तः। अग्रिमे पाठे द्वितीयस्य अध्यायस्य प्रथमं द्वितीयं तृतीयं चतुर्थं च श्लोकं पठिष्यामः। इयं भगवतः श्रीहरेः वाङ्मयी मूर्तिः, अतः अस्याः पूजा अपि वाङ्मयी एव भवेत् इति हेतोः अयम् उपक्रमः संकल्पितः वर्तते। भगवतः अस्यां वाङ्मयपूजायां सर्वेऽपि हरिभक्ताः संलग्नाः भवेयुः। शान्तिमन्त्रं वदामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।